समस्तपापनाशक श्रीविष्णुस्तोत्रम्। परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः। करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च। तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः। हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज। हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्तगोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यमहदत्युग्रं तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव। पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनि नरकावहं। तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि। शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनं। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। परदारपरद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्त मनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः। करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च। तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः। हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज। हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्तगोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यमहदत्युग्रं तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव। पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनिनरकावहं। तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि। शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। परदारपरद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः। करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च। तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः। हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज। हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्तगोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यमहदत्युग्रं तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव। पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनिनरकावहं। तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि। शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। परदारपरद्रव्य जीवहिंसादिके यदा। प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः। करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च। तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः। हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज। हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्तगोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यमहदत्युग्रं तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव। पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनिनरकावहं। तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेच्छृणुयादपि। शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनं। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। परदारपरद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं। प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः। करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च। तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः। हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज। हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्तगोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यमहदत्युग्रं तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव। पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनिनरकावहं। तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेच्छृणुयादपि। शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनं। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। परदारपरद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रन् तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनिनरकावहं तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। परदारपरद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं। विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च। तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः। हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज। हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्तगोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यमहदत्युग्रन् तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव। पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनिनरकावहं। तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि। शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। परदारपरद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः। करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च। तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः। हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज। हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्तगोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यमहदत्युग्रं तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव। पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनिनरकावहम्। तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि। शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनं। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। परदारपरद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः। करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च। तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः। हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज। हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्तगोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यमहदत्युग्रं तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव। पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनिनरकावहम्। तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि। शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। परदारपरद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तमनन्तमपराजितम् विष्णुमीड्यमशेषेण अनादिनिधनं विभुम् विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्तगोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रन् तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनिनरकावहं तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। परदारपरद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्त मनन्तमपराजितम्। विष्णुमीड्यमशेषेण अनादिनिधनं विभुम्। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च। तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत्पापं स्वप्ने द्रष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः। हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज। हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्तगोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं शमयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यमहदत्युग्रं तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव। पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जागृद् यदा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यत्स्थूलं कुयोनिनरकावहम्। तद्यातु प्रशमं सर्व वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूरयस्तत्पदं विष्णोस्तत्सर्वं शमयत्वधम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि। शारीरैर्मानसैर्वाजैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तमघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैस्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। इत्याग्नये महापुराणे सर्वपापप्रायश्चित्त पापनाशन विष्णुस्तोत्रं सम्पूर्णम्।